नमस्ते प्रिय प्रेक्षकाः। अत्र मेल्पत्तूर् नारायणभट्टपादेन विरचितात् श्रीमन्नारायणीयात् नैमित्तिकप्रलयः नाभिगमनात् ब्रह्मणः आविर्भावश्च इति अष्टमतमदशकात् समुद्धृतः नवमः श्लोकः अहमत्र पठामि। विबुध्यजत्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेष सूक्ष्मात्मदया निजान्तस्थितेषु विश्वेश ददाथ दृष्टिम्। अथ श्लोकस्य पदच्छेदः। विबुध्य च तं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् तेषु एव सूक्ष्मात्मदया निजान्तस्थितेषु विश्वेश ददाथ दृष्टिम्। अथ श्लोकस्य अन्वयः। हे जलगर्भशायिन् विश्वेश त्वं विबुध्य च अखिलान् लोकान् प्रलीनान् विलोक्य सूक्ष्मात्मदया निजान्तस्थितेषु तेषु एव दृष्टिं ददाथ। अनन्तरं श्लोकस्य अस्य सारांशः भवन्तः शृण्वन्तु। भो जलान्तस्थायिन् भगवन् निद्रायाः उत्थाप्य भवान् समस्ताः अपि लोकाः भवति लीनत्वं प्राप्तमिति पश्यन् सूक्ष्मरूपान् तान् लोकान् समन्दं ददर्श। धन्यवादः।